विष्णुमयो भवस्तानः ऊर्जेदातनामयैरणाय चक्षुषे यो वस्वतमोरसस्तस्य वाचेतिरणः तस्मारङ्गमो यस्य आपो जनता जनः शुद्धोदकं शुद्धगङ्गाजलं समर्पयामि। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् ऊर्वारुकमिव मृत्योर्मोक्षीयमामृतात्। ॐ श्री साम्ब सदाशिवाय नमो नमः। मृत्युञ्जय महामन्त्रस्य भस्मं समर्पयामि। इति गन्धद्वारा मन्त्रम्। गन्धद्वारां दुरादर्शां नित्यपुष्टां गणेशिनीम् ईश्वरीं सर्वभूतानां तामेव धीयपरिमळा गन्धं समर्पयामि। ॐ गन्धोदकान्ते इति कुङ्कुमोदक पूजामन्त्रं करिष्ये। ॐ कुङ्कुमं काञ्चनन्दीयां कामिन्यां कामासम्भवम् कुङ्कुमेनाशम्भो अलश्यां प्रयश्चमे कुङ्कुमां पूजां समर्पयामि। अरः ॐ बिल्वपत्रे मन्त्रम्। ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्र्यायुधं त्रिजन्म पापसंहारं एकबिल्वं शिवार्पणम्। श्री साम्ब सदाशिवाय नमो नमः। बिल्वपत्राणि समर्पयामि। अथ पुष्पोदकमन्त्रम्। ॐ योपां पुष्पं वेद पुष्पवां प्रजावां पुष्पवान् भवति चन्द्रमावापां पुष्पं पुष्पवां प्रजावां पुष्पवान् भवति पुष्पै पूजयामि। श्री साम्ब सदाशिवाय नमो नमः। पुष्पै पूजयामि। अथ अक्षतामन्त्रम्। ॐ अक्षतां धवलां दिव्यां स्थिलतण्डुलनिस्थितान् अर्पयामि महाभक्त्या प्रसीद परमेश्वरम्। आयने परायणे दूर्वारवन्तपुष्पिणे हृदाश्च पुण्डरीकाणि समुद्रश्च गृहायणे। श्री साम्ब सदाशिवाय नमो नमः। अलङ्करणक्षतां समर्पयामि। दूरसी दूरदूरन्तं दूरदं योऽस्मां दूरदितं दूर्भयं वयं दूर्वामः। अथ धूपमन्त्रं समर्पयामि। धूपमाग्रापयामि। अथ दीपं दर्शयामि। दीपमन्त्रम्। ॐ सुप्रकाशमहादेवा सर्वान्तस्तिरापः सवायाभ्यन्तरं ज्योतिर्दीपोऽयं प्रदीपुषां दीपं दर्शयामि। हरः ॐ अथ कर्पूरोदकं मन्त्रम्। ॐ कर्पूरगौरं करुणावतारं संसारपारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। कर्पूरदीपं दर्शयामि। श्री साम्ब सदाशिवाय नमो नमः। कर्पूरदीपं दर्शयामि। ॐ घण्टानादमन्त्रम्। अथ नैवेद्यमन्त्रम्। नैवेद्यं षड्रसोपेतं भक्ष्यसमन्वितं दधिक्षीरघृतोपेतं नैवेद्यां पीयूषां नैवेद्यां समर्पयामि। श्री साम्ब सदाशिवाय नमो नमः। अथ श्री नैवेद्योदकं पूजां समर्पयामि। अथ ताम्बूलं करिष्ये। ॐ ताम्बूलमन्त्रम्। पूगीफलस्य कर्पूरे नागबले दलयुतां कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतीयुषतां। श्री साम्ब सदाशिवाय नमो नमः। पूगीफल ताम्बूलं समर्पयामि। ॐ अथ दक्षिणोदकमन्त्रम् हिरण्यरूपस्य हिरण्यवर्णः श्रीसाम्बसदाशिवाय नमो नमः इति सुवर्णपुष्पदक्षिणां समर्पयामि। ॐ प्रकृष्टपापनाशाय प्रकृष्टबलसिद्धये प्रदक्षिणं करोमीशा प्रसीद परमेश्वर श्रीसाम्बसदाशिवाय नमो नमः इति शिरसा प्रदक्षिणा नमस्कारं करोमि। नमस्कारः। ॐ वागर्ताय संप्रोक्तो वागर्तावतिपतये जगतः पितरवन्दे पार्वती परमेश्वरो जय मङ्गलं जय नमः पार्वती शिव महादेव इति श्री षोडशोपचार पूजा मन्त्रं समर्पयामि।